एव शक्त्यायुक्तो यदि भवति शक्तः प्रभवितुम् न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि अतस्त्वाम् हरिहर विरिञ्चादिभिरपि प्रणतुं स्तोतुं वा कथमकृत पुण्यः प्रभवति अविद्यानां अन्तस्तिमिर मिहिर द्वीपनगरी जडानां चैतन्य स्तपक करन्द श्रुतिझरी दरिद्राणां चिन्तामणि गुणनिका जन्मजलधौ निमग्नानां दंष्ट्रा मुररिपु वराहस्य भवति वराभीत्य भिनया भयात्रातुं दातुं फलमपि च वाञ्छा समधिकं
शरण्ये लोकानां तव हि चरणावेवनिपुणम्। स्थितं स्वाय
अधिष्ठाने हृदि मरुत माकाशमुपरि मनोपि ब्रूमथे सकलमपि भित्वा कुलपथं सहस्रारे पद्मे सह रहसि पत्या विहरसि चतुर्भिः श्रीकंठे शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूल प्रकृतिभिः चतुश्चत्वारिंशत् वसुधरतराश्र त्रिवलयरिरेखाभिः सार्धं तव चरणकोणा परिणता त्वदीयं सौन्दर्यं तुहिन गिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौ सुख्यात् अमरललना यान्ति तपोभिः दुष्प्रापामपि गिरिश सायुज्य पदवी कवीन्द्राणां चेतकमलवनपालतकरुचिं भजन्ति हि सन्तः कतिचित्
रवि शीत किरण स्मरो हंसश्चक्र तदनु च परामार हरयः हृल्लेखाभिः तिसृभिः अवसानेषु घटिताः भजन्ते वर्णास्ते तव जननी नामावयवता Thank you.
कृते माणिक्यत्वं गगनमणिभिः सान्द्रघटितम्। किरीटन्ते हिमगिरिसुते कीर्तयति सनीडे यच्छायाच रणशबलं चंद्रशकरं धनु शौनां सीरं किमिति न निपत्नाति धीषणां द्युतिविमलं आभाति तवय द्वितीयं तन्मन्ये मुकुट घटितं चंद्रशकलं विपर्यास न्यासात उभयं अपि संभूय चमिथः सुधारे पश्योतिः परिणाम इति राकाः हिमकरः भ्रुवो भुग्नी किंचित् भुवनं भयभंग व्यसनी त्वदी नेत्राभ्यां मधुकर रुचिभ्यां धृतगुणं धनुर्मन्ये सवितरकर गृहीतं रतिपते प्रकोष्ठे
मुष्टौ च स्थगयति निगूढं तरमुमे सूते सहु तव नयनम् अर्कात्मकतया प्रियामा वामं ते सृजति रजनी नायकतया दृष्टि दरदलित हेमाम्भुजरुचि समाधत्ते दिवसनिशयोः अन्तरचरी कर्णयुगं
स्वाद तरलो असूया संसर्गात अलिकनयन किंचि दरुणम् शिवे शृङ्गारार्द्रा ततितरजने उत्सनपरा सरोषा गङ्गाया गिरिश चरिते विस्मयवती हराहिप्यो भीता सरसिरुह सौभाग्य जननी खीषु स्मीराते मयि जननी दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुतं इव पक्ष्माणि दधति पुरां भीतुः चित्त प्रशमरस वित्रावण हरे कर्णाकृष्ट स्मरशर विलासं कलयतः विभक्त त्रैवर्ण्यं व्यतिकरित लीलाञ्जनतया विभाति
त्वन्नेत्र त्रितयमिदं ईशान दैते पुनः स्रष्टु देवा त्रहिणा हरिरुद्रा उपरता रज सत्वं बिभ्रतम इति गुणाना त्रयमिव पशुपति पराधीन हृदय दयामित्रैर्मित्रैः अरुणं धवल श्याम रुचिभिः जगदिदं अशेषं
प्रलयतः परित्रातुं शङ्के परिहृत निमेषास्तव दृशः सरस्वत्या लक्ष्म्या विधिहरिः सपत्नो विहरति रति पातिव्रत्यं शिथिलयति रम्येण वपुषा चिरं जीवन्नेव क्षपितं पशुपाश व्यतिकरः परानन्दाभिख्यं रसयति रसं त्वत् भजनवान्।